इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः नरेन्द्रदत्तः सेमवालः। आदौ मुख्यवार्ताः। नीट परीक्षा प्रकरणम् अधिकृत्य द्वयोरेव सदनयोः कार्याचरणं बाधितं सञ्जातम्। लोकसभा अद्य पूर्णदिवसाय स्थगिता सञ्जाता। झारखण्ड उच्च न्यायालयः अद्य हेमन्त सोरेनाय भूमिप्रवञ्चन प्रकरणेन सम्पृक्ते धनशोधन प्रकरणे कारावासमुक्तिं प्रायच्छत्। राष्ट्रिय राजधान्यां दिल्ल्यां वृष्टिकारणेन अनेकानि स्थलानि जलाधिक्येन प्रपूरितानि सञ्जातानि। अपि च महिला क्रिकेट स्पर्धायाः प्रथमे दिने एमए चिदम्बरम क्रिकेट क्रीडाङ्गणे भारत साउथ अफ्रीका इत्यनयोः मध्ये जायमाने क्रीडाद्वन्द्वे भारतं चतस्रणां क्रीडिकानां हानौ 25,500 धावनाङ्कैः सह क्रीडति। अथ वार्ताः विस्तरेण। नीट परीक्षायां कथिता नियमिततया विषये विपक्षिदलानां विरोधस्य कारणेन अद्य लोकसभा आदिवसं स्थगिता सञ्जाता। राज्यसभा अपि त्रिवारं स्थगिता सञ्जाता। प्रथमस्थगनस्य अनन्तरं यदा मध्याह्ने 12 लोकसभायाः कार्याचरणं समारब्धं तदा कांग्रेस दलस्य सदस्याः अस्मिन् विषये शिक्षामन्त्रिणः धर्मेन्द्रप्रधानस्य त्यागपत्रस्य याचनं कुर्वन्तः उच्चैः उद्घोषितुम् आरब्धवन्तः। कांग्रेस द्रविड़मुनेत्र कडगम डीएमके तृणमूल कांग्रेस समाजवादी पार्टी चेत्यादीनां सांसदाः सदनमध्ये समागतवन्तः। लोकसभायाः अध्यक्षः ओम बिरला इत्यनेन प्रोक्तं यत् अस्य विषयस्य विचारार्थम् एका समितिः निर्मिता अस्ति। सः अवदत् यत् राष्ट्रपत्याभिभाषणस्य धन्यवादप्रस्तावे चर्चायाः समये सदस्याः एतत् विषयम् उत्थापयितुं शक्नुवन्ति। नीट विषये विपक्षस्य चर्चायाः आग्रहम् अङ्गीकृत्य संसदीय कार्याणां मन्त्री किरेन रिजिजुः उक्तवान् यत् अस्मिन् काले राष्ट्रपतिनः धन्यवाद भाषणं संसदस्य द्वयोः सदनयोः संयुक्तसभायां पूर्वनिर्धारितं भवति। तस्मिन् काले किमपि चर्चितुम् आज्ञाप्रदानस्य परम्परा न अस्ति। नीट विषये राज्यसभायाम् अपि कोलाहलः अभवत्। प्रथमस्थगनस्य अनन्तरं यदा मध्याह्ने 12 सदनकार्याचरणं पुनः समारब्धम् अभवत् तदा पुनः कांग्रेस, टीएमसी, डीएमके, आम आदमी पार्टी चेत्यादीनि विपक्षिदलानि पुनः नीट विषये सर्वकारस्य विरुद्धम् उच्चैर्घोषं कर्तुं प्रारभन्। राष्ट्रपति संबोधने धन्यवाद प्रस्तावस्य विषये चर्चां निरन्तरं कुर्वन् भाजपा सांसदः सुधांशु त्रिवेदी सर्वकारस्य उपलब्धीनां प्रकाशनं कृतवान्। पूर्व प्रधानमन्त्री जेडीएस नेता च एचडी देवगौड़ा इत्यनेन उक्तं यत् अन्वेषणं विना उत्तरदायित्वं निर्धारयितुं न शक्यते। सः अवदत् यत् सर्वकारेण केन्द्रीय अन्वेषण विभागाय अनुसन्धानस्य आदेशः पूर्वमेव प्रदत्तः अस्ति। अतः सर्वैः प्रतिवेदनस्य प्रतीक्षा कर्तव्या एव। झारखण्डस्य उच्च न्यायालयः अद्य राज्यस्य पूर्वमुख्यमन्त्रिणे हेमन्त सोरेनाय भूमि प्रवञ्चन प्रकरणेन सम्पृक्ते धनशोधन प्रकरणे कारावासात् मुक्तिं प्रायच्छत्। झारखण्ड मुक्ति मोर्चा इत्यस्य कार्यकारी अध्यक्षः सोरेनः प्रवर्तन निदेशालयेन धनशोधन प्रकरणे अन्वीक्षणाय अस्य वर्षस्य जनवर्याः 31 दिनाङ्के निगडितः आसीत्। 48 वर्षीयः सोरेनः अस्मिन् समये रांचीनगरस्य बिरसा मुण्डा कारावासे बन्धकत्वेन अस्ति। उच्चन्यायालयेन सोरेनस्य बन्धनमुक्तियाचिकाम् अधिकृत्य स्वकीयः निर्णयः जून मासस्य 13 दिनाङ्के सुरक्षितः कृतः आसीत्। राष्ट्रिय राजधान्यां दिल्ल्यां गुरुवासरस्य रात्र्यारभ्य प्रवर्तमानेन वृष्टिकारणेन अनेकानि स्थलानि जलाधिक्येन प्रपूरितानि सञ्जातानि। ऋतुविज्ञान विभागः प्रोक्तवान् यत् विगतासु 24 होरासु दिल्ल्यां 800-200 मिलीमीटर परिमिता वृष्टिः सञ्जाता अस्ति। विगतासु 24 होरासु एव सामान्यतः त्रिगुणित वृष्टिपातेन जनाः कष्टपीडिताः अभवन्। यद्यपि जनाः द्विमासात् प्रवर्तितेन भीषणातपेन पीडिताः सन्ति यस्मात् विमुच्य ते अधुना आनन्दम् अन्वभवन्। शुक्रवासरे दिल्ल्यां न्यूनतम तापमानं 24.7 डिग्री सेल्सियस् इति संसूचितम्, यत् सामान्यतः 3.2 डिग्री सेल्सियस् मितं न्यूनम् आसीत्। राष्ट्रिय राजधान्यां विगतेषु 15 वर्षेषु कदाप्यपि सम्पूर्णे जून मासे 200 मिलीमीटर परिमितं वृष्टिपातं नाभवत्।
दिल्ल्याः राज्यपालः वी.के. सक्सेना अद्य दिल्ल्यां जलप्लावस्य स्थितिं समीक्षितुं सर्वैः अभिकरणैः सह तात्कालिकोपवेशनम् अकरोत्। अस्मिन् उपवेशने दिल्ली जलप्राधिकरणं, सिंचन विभागः, खाद्य विभागः, दिल्ली नगर निगमः, दिल्ल्यारक्षिबलं, दिल्ली विकास प्राधिकरणं, राष्ट्रिय आपद विमोचन बलं चेत्यादयः उपस्थिताः सन्ति। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी अद्य पूर्व प्रधानमन्त्रिणः PV नरसिंहरावस्य इत्यस्य जन्मजयन्त्यावसरे तस्मै श्रद्धाञ्जलिं प्रदत्तवान्। सार्वजनिक सन्देशपटले श्रीमोदी अवदत् यत् PV नरसिंहराववर्यः तस्य नेतृत्वबुद्धिमते अधिकृत्य संस्मरिष्यते। प्रधानमन्त्रिणा प्रोक्तं यत् मरणोपरान्तं देशसेवायै तस्मै अस्य वर्षस्य प्रारम्भे भारतरत्नेति पुरस्कारेण सम्मानितं कुर्वन् भारतसर्वकारः गौरवम् अनुभवति। जम्वाः आधार शिविरात् अद्य प्रातः प्रवर्तमानम् अमरनाथ तीर्थयात्रिणां प्रथमदलम् अद्य अपराह्ने सुदृढसुरक्षायाः मध्ये कश्मीरे प्रवेशम् अकरोत्। तीर्थयात्रिणां कुलगामक्षेत्रस्य जनपदाधिकारिः, राज्य प्रशासनाधिकारिणः, पर्यटन विभागाधिकारिणः च स्वागतम् अकुर्वन्। अस्य वर्षस्य अमरनाथ यात्रा श्वः बालताल चन्दनवाड़ी मार्गयोः समारप्स्यते। उपराज्यपालः मनोज सिन्हा अद्य प्रातः बम बम बोले जय भोलेनाथ चेत्यादिभिः उद्घोषैः सह वार्षिक अमरनाथ यात्रायाः समारम्भम् अकरोत्। तीर्थयात्रिषु देशस्य विभिन्नभागानां जनाः सम्मिलिताः सन्ति। अस्मिन् दले 3,600,400 तीर्थयात्रिणः सन्ति, येषु 32,600,300 पुरुषाः, 11,100 महिलाः, नवबालकाः, 37,200 साधवः च सम्मिलिताः सन्ति। राष्ट्रपति द्रौपदी मुर्मुवर्या अभिभाषणे धन्यवाद प्रस्तावस्य विषये चर्चा अद्य राज्यसभायां नीट प्रकरणे विपक्षस्य कोलाहलस्य मध्ये समारब्धा चर्चायै 21 होरायाः समयः एव निर्धारितः आसीत्। चर्चायाः आरम्भं कुर्वन् भाजपादलस्य सांसदः सुधांशु त्रिवेदी विगत 10 वर्षेषु नरेन्द्रमोदी सर्वकारस्य सफलतायाः उल्लेखं कृतवान्। सद्य समाप्तस्य लोकसभा निर्वाचनस्य विषये सः अवदत् यत् दक्षिणराज्येषु NDA पक्षस्य मतभागः कांग्रेस पक्षस्य अपेक्षया अधिकः अस्ति। त्रिवेदी महोदयः अवदत् यत् कांग्रेस दलं तृतीय प्रयासे अपि लोकसभायां बहुमतं प्राप्तुम् असफलम् अभवत्। सः अवदत् यत् भारतं ब्रिटेनं परित्यज्य विश्वस्य तृतीया बृहत्तमा अर्थव्यवस्था सञ्जाता। श्री त्रिवेदी इत्यनेन प्रोक्तं यत् NDA सर्वकारेण 34 कोटि LED गोलदीपाः वितरिताः सन्ति। सहैव नवीकरणीय ऊर्जायाः दिशि गन्तुं सर्वकारः प्रतिबद्धः अस्ति। चर्चायां भाजपा दलस्य सांसदः राकेश सिन्हा भीमसिंहः, YSR कांग्रेस दलस्य सांसदः गोला बाबूराव चेत्यादयः सदस्याः अपि भागं गृहीतवन्तः। शिक्षामन्त्री धर्मेन्द्र प्रधानः अद्य नीट परीक्षार्थिभ्यः आश्वासनं प्रायच्छत् यत् अपराधिनः विरुध्य कठोरं कार्याचरणं विधास्यते। संसदः बहिः पत्रकारान् सम्बोधयन् सः प्रोक्तवान् यत् सर्वकारः अस्मिन् विषये संवेदनशीलः अस्ति। श्री प्रधानः विद्यार्थिभ्यः अभिभावकेभ्यश्च आश्वासनं प्रायच्छत् यत् सर्वमपि आवश्यकं कार्याचरणं विधास्यते। सः प्रोक्तवान् यत् सर्वकारः सदने कस्मिन्नपि प्रकरणे चर्चायै तत्परः अस्ति। भारतीय न्याय संहिता 2023, भारतीय नागरिक सुरक्षा संहिता 2023, भारतीय साक्ष्य अधिनियम 2023 इत्यादीनि त्रीणि नूतन अपराध विधेयकानि अग्रिममासस्य 1 दिनाङ्कात् क्रियान्वितानि भविष्यन्ति। महिला क्रिकेट स्पर्धायाः प्रथमे दिने MA चिदम्बरम क्रिकेट क्रीडाङ्गणे भारत साउथ अफ्रीका इत्यनयोः मध्ये जायमाने क्रिकेट क्रीडा द्वन्द्वे भारतं चतस्रणां क्रीडिकानां हानौ 25,500 धावनाङ्के सह क्रीडति इति वार्ताः।